सरस्वती महास्वामी भरत अमृत वर्षिणी भगवती अष्टादाध्यायिनी अंबत्वा शयाम्यात्मभावस्थो ज्ञानदीपेन भास्वतादिदेवमजं विभुम् आहुस्त्वा सर्वे देवर्षिर्नारदस्तथा असितो ्याप्यतिष्ठसि कथं विद्यामहं योगीम् विभूतिं च जनार्दना भूयः कथयतृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रूतयः प्राधान्यतः कुरु श्रेष्ठ जम जिनادرिन सरस्वती महास्वामीगलವರಿಗೆ वरतम अद्वैतामृतवर्शिनीं भगवती अष्टादर्शायिनीं अंबत्वा मनुसंधदामि कालबुद्धे पुल्लारव शमोऽध्यायः आहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणान् वक्ष्यामि गच्छपयान्ति अहमज्ञानजं नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वतादिदेवमजं विभुम् आहुस्त्वा सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः भगवन् व्यक्ति व्याप्य तिष्ठसि कथं विद्यामहं योगिं विभूतिं च जनार्दना भूयः कथयतृप्तिर्हि शृण्वतो नास्ति मे मृतम् प्राधान्यतः ಅನುಕ್ಷಣದ ಸುದ್ದಿಗಳಿಗಾಗಿ ವಿಸ್ತಾರ ನ್ಯೂಸ್ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹೊಸ ಸುದ್ದಿಗಳ ನೋಟಿಫಿಕೇಶನ್ಗಾಗಿ ವೆಲ್ ಐಕಾನ್ ಕ್ಲಿಕ್ ಮಾಡಿ ಲೇಟೆಸ್ಟ್ ಅಪ್ಡೇಟ್ಸ್ಗಾಗಿ ಡಬ್ಲ್ಯೂ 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 ಡಾಟ್ ವಿಸ್ತಾರ ನ್ಯೂಸ್ ಡಾಟ್ ಕಾಮ್ ವೆಬ್ಸೈಟ್ಗೆ ವಿಸಿಟ್ ಮಾಡಿ ಅಂಗೈಯಲ್ಲೇ ಜಗತ್ತಿನ ಸುದ್ದಿ ತಿಳಿಯಲು ವಿಸ್ತಾರ ನ್ಯೂಸ್ ಕನ್ನಡ ಆಪ್ ಡೌನ್ಲೋಡ್ ಮಾಡಿ